नमस्कारः। मम गुरुजनाः प्रियाः सहछात्राः च। मम नाम कल्याणी मोक्षा इति। अहं तृतीयकक्षायां पठामि। अद्य अहं भवद्भ्यः मम विद्यालयस्य स्थितिं वदामि। मम विद्यालयस्य नाम श्रीनवचेतनविद्यालयः अस्ति। मम पाठशाला 2004तमे वर्षे आरब्धा। अस्मिन् वर्षे मम पाठशाला 20 वर्षाणि पूर्णानि कुर्वती अस्ति। मम विद्यालये छात्राः नर्सरीतः 12कक्षापर्यन्तं पठन्ति। अस्माकं गुरुजनाः प्रेम्णा पाठयन्ति। वयं तस्य आदरं कुर्मः। मम विद्यालये पुस्तकालयः, सङ्गणकप्रयोगशालाः, कार्यालयः च अस्ति। अस्माकं विद्यालये शिक्षणान्तरं कराटे, सङ्गीतं, नृत्यं च इत्यादीनि कलाः पाठयन्ते। હવે હું સંસ્કૃતમાં શ્લોક રજૂ કરીશ. મંગલમ સહજાનંદઃ શ્રીહરિર્મંગલમ શુભમ મંગલમ નીલકંઠો હિ સ્વામિનારાયણ સદા. ગીતાયામક્ષર બ્રહ્મઘોષः પ્રથમે બ્રહ્મભાવસ્ય શૂન્યત્વે અર્જુન મૂઢતા અતઃ સમગ્ર ગીતા